अस्तु मान्याः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मन्त्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे पतितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भगवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे आम् हा, षट्चत्वारिंशः पाठः गतपाठः प्रवृत्तः अस्मिन् पाठे। तत्र हा, सर्वादौ वयं सूत्रं पठितवन्तः। ऊः सर्वयोर्दारिसहोः इति। तत्र पुर् अपि च सर्व इति पुर् अपि च सर्व इत्यनयोः सुबन्तयोः कर्मणोः उपपदयोः सतोः यथासङ्ख्यं तत्र दारी अपि च सः इति आभ्यां धातुभ्यां खच् इति प्रत्ययः भवति। पुरन्दारयतीति पुरन्दरः इति रूपं साधितं। वाचञ्यमपुरन्दरौ च इत्यनेन पुरशब्दस्य अमन्तत्वं च तत्र निपातितम्। एवमेव सर्वं सहते इति सर्वं सहः इति साधितं। ततः स हि ग्रहणम् असंज्ञार्थम् इति तत्र उक्तम्। यतोहि संज्ञायां भ्रीतृवृजिधारिसहितविदमः इत्यनेन तत्र खच् प्रत्ययः सिद्धः भवति। तर्हि अत्र स हि ग्रहणम् असंज्ञार्थं कृतं वर्तते इति च तत्र उक्तम्। अपि च काशिकायाम् उक्तवार्तिकानुसारं भगे च दारेः इति वार्तिकं यत् पठितं तदनुसारं तत्र भगन्धारयतीति भगन्धरः इति रूपं साधितं। बाहुलका बाहुलकेन नाम कृतो बहुलमिति यः सिद्धान्तः पूर्वमुक्तः वर्तते तं सिद्धान्तं पुरस्कृत्य बाहुलकेन इदं तत्र सिद्धं भवति इति आहुः इति कथयन्ति विद्वांसः इति एतावान् विषयः गते पाठे प्रवृत्तः। अधुना नाम एषः अस्माकं क्रमे षट्चत्वारिंशः पाठः आसीत्। इदानीं तावत् अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्यास्य सप्तचत्वारिंशः पाठः आरभ्यते। मम शब्दः श्रूयते खलु महोदय? आम् आचार्य, सम्यक् श्रूयते। ध- प्रणमामि आचार्य। नमो नमः, धन्यवादः। तर्हि अधुना वयम् अग्रे अग्रिमं सूत्रं पठामः। अग्रे सूत्रमस्ति सर्वकूलाभ्रकरीषेषु कषः इति। तत्र सर्वश्च कूलञ्च अभ्रञ्च अपि च करीषश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। सर्वकूलाभ्रकरीषे सर्वकूलाभ्रकरीषाः तेषु सर्वकूलाभ्रकरीषेषु तत्र कर्मणि इति अनुवर्तते। कर्मण्यण् इत्यतः प्रियवशेवदः खच् इत्यतः खच् सुपिस्थः इत्यतः सुपि धातोः प्रत्ययः परश्च एते अन्ये च अधिकाराः सम्बद्धाः भवन्ति। सूत्रस्य अर्थः सरलः एव इति कृत्वा मूले सूत्रार्थः नोक्तः। तत्र सर्व इति उपपदे कर्मभूते सर्व इति उपपदे कूल इति उपपदे अभ्र इति उपपदे किञ्च करीष इति उपपदे तत्र कष धातोः
खच् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। क्रमशः उदाहरणानि पश्यामः। यथा सर्वं कषः खलः इति अस्ति। अ, तत्र कषधातुः यः भवति सः हिंसार्थकः भवति। अतः सर्वं कषः खलः नाम सर्वमपि हिनस्ति अथवा नाशयति, नष्टं करोति, तादृशः खलः नाम दुष्टः सर्वं कषः इति उच्यते। तर्हि लौकिकविग्रहस्य भविष्यति सर्वं कषति इति। ततः अलौकिकविग्रहस्य भवति सर्व कष। ततः सर्वकूलाभ्रकरीषेषु कषः इत्यनेन खच् इति प्रत्ययः भवति, तस्य अवशिष्यते। कष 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 इति सिद्धं भवति। ततः विभक्तिलोपः भवति, नाम सुबोधातुप्रातिपदिकयोः उपपदसमासः सर्वकष इति स्थिते अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमे सर्वं कष नाम मुमः अनुस्वारः भवति, तस्य परसवर्णत्वं भवति, अतः सर्वं कषः इति रूपं सिद्धं भवति। खलः इत्यस्य विशेषणमिदं भवति। इदानीं कूल इति उपपदे रूपं साधयामः। कूलङ्कषा नदी इति। तादृशी नदी या कूलङ्कषा भवति, तर्हि विग्रहः अत्रापि तथैव कूलङ्कषति। अन्यत् सर्वं कार्यं पूर्वदेव भविष्यति, टाप् भविष्यति अजाद्यतष्टाप्, यतः नद्याः विशेषणमिदम् इति कारणतः। कूलं नाम तत्र नद्याः तटप्रदेशे अथवा तटप्रदेशात् लघु जलस्य मार्गविशेषः निर्मितः भवति, येन जलं क्षेत्राणि प्रति नीयते। अतः तादृशी एषा नदी वर्तते या स्वप्रवाहेण तत्र कूलस्य नाशं करोति। कूलस्य हिंसा, कषहिंसा, हिंसा नाम नाशं करोति। तादृशी एषा कूलङ्कषा नदी वर्तते। यथा अद्यत्वे अत्र हिमाचलप्रदेशे बह्व्यः नद्याः कूलङ्कषाः जाताः वर्तन्ते। कूलङ्कषाः किं बहून् ग्रामान् एव तत्र कषन्त्यः सन्ति नद्यः अद्यत्वे अत्र। अस्तु, अ, परन्तु अत्र तु वयं कूलातिरिक्तम् अथवा सर्वातिरिक्तम् अथवा सूत्रे यानि उपपदानि पठितानि सन्ति तानि उपपदानि विहाय समस्तपदं निर्मातुं न शक्नुमः। यदि अन्यत् किमपि कर्म विवक्षितं तर्हि तत्र वाक्यमेव प्रयोक्तव्यं, समासः न कर्तुं शक्यते। हा, समासः तु एषु उपपदेषु सत्सु एव कर्तुं शक्यते यानि उपपदानि अत्र सूत्रे परिगणितानि वर्तन्ते इति। ततः अग्रिमम् उपपदं भवति अभ्रम्। अभ्रम् इति। तत्र अभ्रङ्कषो वायुः इति। तत्र अभ्रङ्कषति विग्रहः सः एव। तत्र अभ्रं भवति मेघः। नाम एषः वायुः तादृशः वर्तते यः मेघं नाशयति, नाम वेगेन आगत्य मेघस्य विघटनं करोति अथवा मेघम् इतस्ततः नयति। अतः तादृशः एषः अभ्रङ्कषः वायुः भवति। अन्तिमम् उपपदं वर्तते सूत्रे करीष। करीषङ्कषा वात्या इति। तत्र करीष करीशं किं भवति नाम, करीशं कषति विग्रहः तु एवमेव भवति। करीशं नाम तत्र गोमयेन गोमयस्य शुष्कम् अथवा शुष्कीकृतः खण्डविशेषः करीश इति उच्यते। तत्र यागादिषु अपि तस्य प्रयोगः भवति। अग्नेः प्रज्वालनाय अपि तस्य प्रयोगः भवति। अतः तत्र तादृश अर्थः करीशशब्दस्य भवति, पुल्लिङ्गे सः शब्दः भवति।
तत्र अमरकोशकारः तु साक्षादेव कथयति शुष्कगोमयं शुष्कगोमयं करीशम् इति उच्यते। तर्हि एषा वात्या नाम वायोः चण्डवायुः अथवा प्रचण्डवायुः या भवति यः भवति प्रचण्डवायुः झञ्झावाताः झञ्झावातसदृशः यः वायुः सः वायुः वात्या इति उच्यते। अतः एषा वात्या तादृशी वर्तते या करीशङ्कषा वर्तते। तथा नाम गोष्ठात् बहिः करीशाः स्थापिताः वर्तन्ते। अतः तत्र वायुः आगत्य नाम वात्या महती वात्या आगत्य तान् करीषान् नाशयति। नाम डाययति डायित्वा अन्यत्र नयति नाशयति हिंसां करोति। अतः तादृशी एषा वात्या करीषङ्कषा वात्या वर्तते इति अभिप्रायः इति अस्य सूत्रस्य इमानि उदाहरणानि भवन्ति। अ, एतत् सूत्रं स्पष्टं चेत् तर्हि अग्रिमं सूत्रम् अधुना पठामः मन्यः। नमस्कारं महोदय। महोदय। विलम्बेन वर्तते। तत्र सूत्रे सर्वकुलाभ्रक अस्ति। अभ्रकरीषेषु कषः इति उक्तं। तत्र कषः इति धातु आ, तत्र कथं जानीमः? सप्तमी विभक्त्याम् अस्ति किल तत्र। आ, एतत्तु इतरेतर द्वन्द्वः समासः। हम्म। नाम किं कथं ज्ञातव्यम् इति? कषः इति प्रथमान्तम् अस्ति वा न नै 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 किमस्ति? कषः इति पञ्चम्यन्तमस्ति पञ्चमी विभक्तेः एकवचनात्। नाम पञ्चम्यन्तं किमर्थम् उक्तम्? तदेव नाम सर्वकूल अभ्रकरीष मह्म्, एतानि यदा उपपदानि भवन्ति अथवा एतेषु उपपदेषु सत्सु अस्तु। कषधातोः खच् भवति अतः पञ्चमी प्रयुक्ता। ओ अस्तु, पञ्चमी। अतः सर्वयोगः अं योगः कष् योगः खच् भवति वा महोदय? आम् तत्र सर्व अथवा कूल अथवा अभ्रक अथवा करीष एतानि अम् अम् उपपदानि यदा भवन्ति तदा द्वितीय सर्वं। सर्वं कूलम् अभ्रं करीशम् एवं द्वितीयान्तानि कर्मपदानि इमानि यदा अस्तु। उपपदानि भवन्ति उपपदम्। तदा कषधातोः खच् प्रत्ययः भवति इति। अस्तु अतः कषः अस्तु। इत्यत्र पञ्चमी प्रयुक्ता। ओ अस्तु अस्तु महोदय, अवगतं। धन्यवादः। अस्तु। एवम् अग्रिमं सूत्रं भवति मेघर्तिभयेषु कृञः इति। तत्र मेघश्च ऋतिश्च भयञ्च मेघर्तिभयानि मेघ ऋति अत्र गुणः अस्ति मेघर्तिभयानि तेषु मेघर्तिभयेषु सप्तमी विभक्तेः बहुवचनान्तं भवति। कृञः एतत् पञ्चमी विभक्तेः एकवचनान्तं भवति। कर्मण्यण् इत्यतः कर्मणि सुपिस्तः इत्यतः सुपि प्रियपदे वशः खच् इत्यतः खच् इति च अनुवर्तते। सूत्रार्थः सरलः एव इति कृत्वा मूलेनोक्तः स च एवं ज्ञातव्यः यत् मेघं ऋतिं भयम् एवं द्वितीयान्तानि कर्मपदानि यदा उपपदभूतानि भवन्ति तदा तत्र कृ इति धातोः क्रियः इति पञ्चम्यन्तम् अस्ति कृ इति डुक्रियकरणे इति धातोः खच् इति प्रत्ययः भवति इति। तर्हि क्रमशः उदाहरणानि तत्र पश्यामः। मेघङ्करः मेघं करोति इति विग्रहः। मेघं कः करोति? इन्द्रः करोति वा अथवा सृष्टेः क्रमविशेषः एकः अस्ति येन मेघः निर्मितः भवति यः मेघस्य निर्माणं करोति। समुद्रः अपि मेघं करोति अतः मेघङ्करः समुद्रः अपि भवितुमर्हति इन्द्रोऽपि भवितुमर्हति। यः कोऽपि मेघस्य निर्माणे तत्र भागं वहति सः मेघङ्करः भवितुमर्हति।
अतः मेघं करोति इति विग्रहे मेघम् इति कर्मण्युपपदे कृधातोः तत्र अ, अण् इति प्रत्ययः भवति। अण् इति प्रत्ययः प्राप्तः भवति केन कर्मण्यण् इत्यनेन, परन्तु मेघर्तिभयेषु क्रियः इत्यनेन खच् एव भवति। तर्हि मेघ कृ खच्, खचः अवशिष्यते सार्वधातुकार्धधातुकयोः इत्यनेन, यतः खच् आर्धधातुकसंज्ञकः अस्ति, आर्धधातुकं शेषः इत्यनेन। अतः सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण धातोः गुणः भवति। ऋस्थाने अ इति गुणः उरन् रपरः इति परिभाषा साहाय्येन रपरः सन् प्रवर्तते। अतः मेघ अं करा, क्षन्तव्य सुब्लुक्तु जायते एव, मेघः करा इति स्थिते। ततः अत्र अरुर्दिशतजन्तस्य मुम् इत्यनेन मुमागमः भवति, तस्य अनुस्वारः अनुस्वारत्वात् परसवर्णः मेघङ्करः इति प्रयोगः सिद्धः भवति यदा विभक्तिकार्यं कुर्मः इति एकम् उदाहरणम्। एवमेव उदाहरणान्तरं अ, तत्र भवति ऋतिङ्करः। ऋतिः भवति गमनं, ऋगतौ इति धातोः भावे क्तिन् प्रत्ययः भवति। नाम ऋतिः नाम गमनक्रिया इति भावः। तर्हि गमनं करोति यः सः ऋतिङ्करः, सः यः कोऽपि भवितुमर्हति। तर्हि रीति इति उपपदे कृधातोः खच् प्रत्यये अन्यत् मुमादिकम् अन्या च सर्वापि प्रक्रिया पूर्वदेव भवति, ऋतिङ्करः इति रूपं सिद्धं भवति। एवमेव भयम् इति उपपदे भयं करोति इति भयङ्करः इति च प्रयोगः सिद्धः भवति। ततः कथयति भयशब्दविषये विशेषं करोति, कथयति भयशब्देन तदन्तविधिः। नाम प्रकृते भयशब्दः यः वर्तते, नाम भय इति उपपदे सति अपि कृधातोः खच् भवति, परन्तु भयान्तशब्दः यदि उपपदभूतः वर्तते तस्मादपि अच् प्रत्ययः भवति। अतः अभयङ्करोति इति अभयङ्करः, तदन्तविधेः मानं किम्? क्षणमेकं, व्याख्याता किं कथयति? हा, हा, अभयङ्करशब्दं साधयितुमाह भयशब्देन तदन्तविधिः। इदञ्च येन विधिस्तदन्तस्य इत्यत्र भाष्ये स्पष्टम् भाष्ये उक्तम् अस्ति। भाष्ये तत्र सिद्धान्तरूपेण वा अथवा तत्र किमित्युच्यते, सिद्धान्तरूपेण वा अथवा वार्तिकरूपेण वा कथितं स्यात्, कुत्र येन विधिस्तदन्तस्य इत्यत्र। अथ तत्रत्यं विषयम् आनीय अत्र उक्तवान् यत् भयशब्दविषये तदन्तविधिः अत्र करणीयः, अभयङ्करः इति भवति। तर्हि भवन्तः चिन्तयेयुः किं मेघऋति इत्यत्र तदन्तविधिः न भवितुमर्हति वा? अमेघङ्करः ऋतिङ्करः न, अत्र तदन्तशब्द भयान्तशब्दः अभय इति भवति, न भयम् अभयम्, अभयं करोति इति अभयङ्करः एवं रीत्या तत्र भवति। परन्तु तत्र हा नाम एतद् वचनविनापि तदन्तविधिः भवितुं नार्हति वा इति चेत् न भवितुमर्हति। तत्र अस्माभिः तदन्तविधेः केचन निषेधाः पठिताः आसन्, भवन्तः स्मरेयुः, येन विधिस्तदन्तस्य इत्यत्र विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य। ततः परं किमुक्तम्? उगितवर्णग्रहणवर्जम्, न ततः पूर्वमुक्तं समासप्रत्ययविधौ प्रतिषेधः। तर्हि खच् प्रत्ययविधिः अत्र अस्ति, खच् प्रत्ययविधौ कर्तव्ये, तदन्तविधिः न भवति। अतः
मेघादिषु उपपदेषु सत्सु तु क्रियः खच् भवेत्, परन्तु मेघान्तेषु उपपदेषु सत्सु खच् न भवेत्। परन्तु भयान्तशब्दे शब्दात् क्वचित् खच् अपेक्षितः। अतः भाष्ये उक्तप्रतिपादनानुसारं प्रकृते प्रत्ययविधौ प्रतिषेधः इति न प्रवर्तते, भयशब्दविषये एव। नाम तदन्तविधेः निषेधः न प्रवर्तते, परन्तु तदन्तविधिः प्रवर्तते एव इति कारणात् भयान्तशब्दः यः अभय इति तादृशे उपपदे सत्यपि कृधातोः खच् प्रत्यये सति अभयङ्करः इति प्रयोगः साधयितुं शक्यते इति भावः। महोदय पुनः वदति वा कथं तत्र तदन्तविधिः केवलं भयशब्दस्य एव गृहीतम्? भाष्ये प्रतिपादनानुसारं तदन्तविधि न तदन्तविधेः निषेधः अस्ति वस्तुतः अत्र। तत्र संज्ञाप्रकरणे पठितम् अस्माभिः तदन्तविधेः निषेधः पठितः समासप्रत्ययविधौ हा प्रतिषेधः इति। हा सत्यं सत्यम् अस्तु। समासविधौ तर्हि प्रत्ययविधौ। सर्वेषु न भवति केवल हा हा केवलं भयशब्दविषये एव। प्रत्ययविध। हा, भयशब्दविषये एव तत्र तदन्तविधिः भाष्यप्रामाण्यं पुरस्कृत्य प्रतिपाद्यते इति भावः। अतः प्रत्ययविधौ प्रत्ययविधौ इत्युक्ते कुत्र कुत्र न भवति? किमिति प्रत्ययविधौ इत्युक्ते कुत्र न भवति महोदय? नाम प्रत्ययविधा यत्किमपि यः कोऽपि प्रत्ययः भवतु नाम तत्र भाष्ये नाम तत्र अ, प्रायः कुत्र अत्र किमिति चेत्, अस्माभिः येन विधिस्तदन्तस्य इत्यत्र उदाहरणानि दृष्टानि आसन्। तत्र विस्तरेण एषः विषयः चर्चितः। विधिस्तदन्तस्य अत्र अत्र पश्यन्तु। नडादिभ्यः फक् समासप्रत्ययविधौ प्रतिषेधः समासविधौ प्रत्ययविधौ च तदन्तविधे प्रतिषेधो वाच्य इत्यर्थः। तेन कृष्णं परमश्रितः इत्यत्र द्वितीयाश्रिता इति समासो न भवति। सम्यक् सूत्रनडस्य गोत्रापत्यं सौत्रनाडिः अत इयं। नाम तत्र नडादिभ्यः फक् इत्यनेन फक् न भवति। नाम नाम नडादिभ्यः एव फक्, नडान्तात् न भक् इति भावः। अतः अन्यथा सौत्रनाडायनः इति भवेत् फक् प्रत्ययः यदि कृतः स्यात्। अतः प्रत्ययविधौ समासविधेः प्रतिषेधः वक्तव्यः इति एषः सर्वोऽपि विषयः विस्तरेण येन विधिस्तदन्तस्य इति सूत्रपठनसमये संज्ञाप्रकरणे पाठितः अस्ति महोदय। अस्तु पठामि महोदय पुनः एकवारम्। द्वितीयः प्रश्नः यदि कृधातुतः अन्येषु शब्देषु समासः न भवति इति एव अवगन्तव्यः वा? नाम खच् प्रत्ययः न भवति। समा खच् अस्तु खच् प्रत्ययः न भवति अस्तु। एव वस्तुतः अत्र उपपदसमासः तु सर्वत्र अस्ति एव। उपपदसमासस्य इमानि उदाहरणानि। अस्तु परन्तु खच् एतानि इत्यनेन एतानि उपपदानि यानि सन्ति तानि विहाय तत्र कृधातोः खच् न भविष्यति इति भावः। क्वचित् अस्तु अपवादः चेत् ते तु भवन्ति। अग्रे अस्ति इतोपि क्षेमप्रियमद्रेण च इत्यत्र इतोपि काचित् खच् व्यवस्था अस्ति। खच् इत्यनेन ममागमः भवति इत्येव तत्र सौकर्यमस्ति, अन्येषु न भवति इति एव किल महोदय? खच् खच् चेत् अतएव मुम् इति आत्मा अरुर्दुषदजन्तस्य मम् इत्यनेन भवति इति। अस्तु महोदय। ततः अग्रिमं सूत्रं पठामः। अवगतं लक्ष्मणन् महोदय? आम् आचार्य आम्। अस्तु।
क्षेमप्रियमद्रेण च इत्यस्ति। तत्र क्षेमप्रियमद्रे सप्तमी विभक्तेः एकवचनमस्ति। अण इति प्रथमान्तं च इति अव्ययं भवति। क्षेमप्रियमद्रे इत्यत्र समाहारद्वन्द्वः भवति। क्षेमश्च प्रियश्च मद्रञ्च क्षेमप्रियमद्रं तस्मिन् क्षेमप्रियमद्रे एवं रीत्या। कर्मण्यण् इत्यतः कर्मणि, सुपिस्थः इत्यतः सुपि, प्रियवशवदः खच् इत्यतः खच्, धातोः प्रत्ययः परश्च एते अन्ये अधिकाराः च अत्र सम्बद्धाः भवन्ति। सूत्रार्थः मूले उक्तः एव। एषु नाम एषु उपपदेषु क्रियः अण् स्यात्। क्रिय यः धातुः तस्मात् अण् इति प्रत्ययो भवति इति। सूत्रे चग्रहणेन किं सिद्ध्यति तदपि कथयति अग्रे। चात् खच् नाम खच् अपि भवति। तर्हि इतः परम् अण् प्रत्ययान्तानि अपि रूपाणि भविष्यन्ति, खच् प्रत्ययान्तानि अपि रूपाणि भविष्यन्ति, परन्तु उपपदानि तु इमानि एव अपेक्षितानि। क्षेम वा प्रिय वा मद्र वा इति। तर्हि साधयामः। एकं साधितं चेत् अन्येषामपि साधने कष्टं न भविष्यति। क्षेमं करोति इति क्षेमं करः अथवा क्षेमकारः। क्षेमं करोति इति विग्रहे क्षेमम् इति कर्मण्युपपदे क्षेमप्रियमद्रेण च इत्यनेन खच् प्रत्ययः भवति। कृ धातोः क्षेम अं कृ खच्, खचः अवशिष्यते, धातोः गुण। क्षेम कर सुब्लुक् उपपदमतिङ् इति उपपदसमासः। क्षेमकर इति स्थिते अरुर्दुषितजन्तस्य मुम् इत्यनेन मुमागमः भवति। क्षेम म कर, मकारस्य अनुस्वारः परसवर्णं च कुर्मः, क्षेमङ्करः इति प्रयोगः भवति। यस्मिन् तु पक्षे एषः खच् न भवति तस्मिन् पक्षे तत्र अण् अपि भवति अनेनैव सूत्रेण। अतः क्षेमं करोति इति क्षेमकारः, यथा अण्णन्तः प्रयोगः कुम्भं करोति इति कुम्भकारः इति साधितं तद्वत् क्षेमकारः नाम अचोन्यण् इति इत्यनेन कृ इत्यत्र ऋवर्णस्य वृद्धौ क्षेमकारः इति प्रयोगः सिद्धः भवति। क्षेमं नाम मङ्गलम्, तत् करोति यः सः ईश्वरादिः। प्रिय उपपदे प्रियङ्करः प्रियकारः। प्रियं करोति, अस्माकं यत् प्रियं वर्तते तत् करोति। यदस्माकं कृते रोचते तत् प्रियमेव भवति। तत् यः करोति तत् प्रियङ्करः अथवा प्रियकारः भवति इति। एवमेव मद्रं करोति, मद्रं करोति इति मद्रं करोति इति इत्यर्थे मद्रङ्करः इत्यपि प्रयोगः भवितुमर्हति, मद्रकारः इत्यपि प्रयोगः भवितुमर्हति। मद्रं नाम कल्याण इत्येव। भद्रं मद्रम् अनयोः समानः अर्थः। चेन्नैनगरस्य पुरातनं नाम मद्रासः इति। तर्हि मद्रे आसः यस्य क्षेत्रस्य सः मद्रासक्षेत्र। आसः नाम उपवेशनं, मद्रं नाम भद्रं मङ्गलं। मङ्गले उपवेशनम् अर्थात् स्थितिः वर्तते यस्य। अस्तु, तत्र तु बहुव्रीहि आश्रयणीयः स्यात्। आस उपवेशने इति धातुः भवति तत्र। अस्तु भवतु। तस्य नाम शब्दवशात् एवं स्मृतं, यद्यपि तथा अत्र तस्य प्रसङ्गः नास्ति। मद्रशब्दः एव अत्र प्रसङ्गे अस्ति, मद्रास नगरं प्रसङ्गे नास्ति। अस्तु, इमानि उदाहरणानि भवद्भिः अवगतानि स्युः इति चिन्तयामि। कश्चन प्रश्नः चेत् प्रष्टुं शक्यते। अग्रे अत्र सिद्धान्तः किञ्चित् अस्ति। वेति वाच्ये अणग्रहणं हेत्वादिषु टोमाभूदिति। नाम अणग्रहणं व्यर्थं, पूर्वपक्षः अत्र कश्चन भवति।
अणग्रहणस्य अपेक्षा नास्ति। तथैव तत्र सूत्रमेतावदेव करणीयं, क्षेमप्रियमद्रेण वा, क्षन्तव्य, सूत्रप्रियमद्रे मद्रे वा च, एवं करणीयम्। सूत्रप्रियमद्रे वा च, वा इति विकल्पेन पक्षे अणसिद्धः भवति एव, च ग्रहणसामर्थ्यात् खच् अपि लप्स्यते एव। यथा अनुवृत्त्या अणलभ्यमानः अस्ति खलु, कर्मण्यण् इत्यतः अणलभ्यमानः अस्ति, सः एव अत्र विकल्पनीयः। पुनः अणग्रहणं न करणीयं, तस्य अनुवृत्त्या एव लाभः भवति। अतः क्षेमप्रियमद्रे वा च अथवा क्षेमप्रियमद्रे च वा, एवं सूत्रं करणीयं। च पूर्वं वा परं वा किमपि, नाम तत्र वा योजनीयम् अणस्थाने इति तावदेव। अनुवृत्त्या अणपि लप्स्यते, च ग्रहणेन खचपि लप्स्यते, अपेक्षितानि रूपाणि भविष्यन्ति इति। नाम तथा वक्तुं शक्यते स्म, तथापि अणग्रहणं कृतं, नाम वेति वाच्ये, नाम वा इति वक्तव्ये, नाम वक्तव्यमासीत्, तथापि अण् इति ग्रहणं कृतं, तथापि अणग्रहणं कृतं, तत्र किमपि विवक्षितमस्ति सूत्रकारस्य। किं विवक्षितमस्ति? हेत्वादिषु टोमा भूदिति। पूर्वमस्माभिः सूत्रमेकं पठितं, क्रियो हेतुताच्छील्यानुलोम्येषु इति। तर्हि तत्र क्षेम उपपदे, प्रिय उपपदे, मद्र उपपदे च कृधातोः यदि हेत्वादयः अर्थाः विवक्षिताः सन्ति, एतत् सर्वं पूर्वं विस्तरेण पठितम्। हेतु ताच्छील्यानुलोमेषु, हेत्वर्थे तत्र उदाहरणं पठितं, ताच्छील्यार्थे उदाहरणं पठितम्, आनुलोम्यार्थे उदाहरणं पठितं, तस्य ते अर्थाः सोदाहरणं चर्चिताः। तर्हि ते अर्थाः यदि विवक्षिताः भवेयुः, तर्हि तेषु अर्थेषु टप्रत्ययः न स्यात् विधानसामर्थ्यात्। ते अर्थाः यदि विवक्षिताः तदापि खच् अपि च अण एव भवेत्। एतदर्थं तत्र अणः ग्रहणं कृतं वर्तते विशेषेण सूत्रे। अतः हेतुताच्छील्यानुलोमेषु इत्यनेन कृधातोः क्षेमादिषु उपपदेषु टप्रत्ययः यः प्राप्तः भवति, तस्य बाधनाय प्रकृते अणग्रहणं कृतं वर्तते इति सिद्धान्तः। एषः सिद्धान्तः अवगतश्चेत् अग्रिमा पङ्क्तिः तर्हि अवगम्येत। तत्र तप्रत्यय न बाध्य तप्रत्ययस्य बाधा न भवति इत्येव वक्षा अस्ति न महोदय? यदि सूत्रे अणग्रहणं न कुर्यात्, यदि सूत्रं ओ अस्तु। क्षेमप्रियमद्रे वाच अथवा परन्तु क्षेमप्रियमद्रे च वा इत्येव यदि कुर्यात् तर्हि तर्हि वा इति उक्तत्वात् टप्रत्ययस्य बाधा कथं भवति? न भविष्यति खलु। वा इति उक्तत्वात् न भविष्यति, अण् इति हम्म। उक्तत्वात् तु भविष्यति। ओ, बाधा सिद्धेति करणीयं वा न करणीयम् इति नैव टप्रत्ययस्य बाधः अपेक्षितः। हेत्वादिषु एषु त मा भूत् इति उक्तत्वात् न मा भूत् इति उक्तं किल? न भवेत् इत्यर्थः। हा, न भवेत्। तर्हि तत्र अण् इति सूत्रे उक्तत्वात् तत्र टप्रत्ययस्य बाधा कथं कथं न भवति? भवति इति? अण् इति उक्तत्वादेव टप्रत्ययस्य बाधः भवति खलु। परन्तु उक्तं किल सूत्रे? अत एव बाधः अपि अपेक्षितः, स च जायते। आ, न न अवगतं सिद्धे महोदय। सति आरभ्यमाणः विधिनियमाय भवति। अर्थात् सत्यं। अर्थात् सूत्रे अण् नास्ति, वा इत्येव गृहीतम्, तर्हि वा ग्रहणसामर्थ्यादेव तत्र खच् पाक्षिकः भविष्यति, अनुवृत्त्या पक्षे च यः अण् आगच्छति सः भविष्यति। क्षेमप्रियमद्रे वाच इति यदि सूत्रं कृतं तर्हि कः अर्थः अस्तु भविष्यति? अस्तु। तथा चेत् प्रायः, हा, तथा चेत् च ग्रहणस्यापि अपेक्षा नास्ति, सत्यं। च ग्रहणस्यापि अपेक्षा नास्ति, सूत्रमेतावदेव करणीयं, क्षेमप्रियमद्रे वा
तस्य को अर्थः भविष्यति? नाम खच् विकल्पेन भवति इति अर्थः भविष्यति। तर्हि विकल्पे पक्षे कः प्रत्ययः इति चेत् अनुवृत्त्या लभ्यमानः अण्, तावदेव। तर्हि वाग्ग्रहणेनैव पाक्षिकस्य अणः लाभः नाम प्राप्तिः जायमाना अस्ति खलु। तर्हि अणग्रहणं किमर्थम्? अणग्रहणं वाग्ग्रहणेनैव सिद्ध्यति खलु। त- तथापि अणग्रहणं यत् कृतं तद् ज्ञापयति यत् हेत्वादिषु टप् प्रत्ययः अत्र नापेक्षितः, हेत्वादिषु अपि अत्र अण एव खच एव च अपेक्षितः इति भावः। अस्तु अस्तु महोदय, अवगतं महोदय, क्षम्यताम्। अवगतं खलु? एतदर्थम्। तर्हि अत्र पुनः कश्चन प्रश्नः उपस्थाप्यते। यदि हेत्वादिषु टप् प्रत्ययः नापेक्षितः इति उच्यते, तर्हि कथम् अल्पारम्भः क्षेमकरः इति श्रूयते प्रयोगः? क्षेमकरः। अत्र हेत्वादिषु टप् प्रत्यय हेत्वर्थः अत्र हेत्वादयः अर्थाः अत्र सन्ति। नाम क्षेमं करोति इति क्षेमकरः, तादृशक्षेमकरणे अल्पारम्भः हेतुः भवति, कारणं भवति। मङ्गलकरः एषः अल्पारम्भः, नाम अल्पं यदा ग्रन्थान्ते पाठयन्ति खलु आचार्याः, तर्हि प्रथमे दिवसे ते किञ्चिदेव पाठयन्ति, बहु न पाठयन्ति। तत्र हेतुः भवति, नाम अल्पारम्भः तत्र क्षेमाय हेतुः, क्षेमे हेतुः भवति। अन्यथा छात्राः प्रथमे दिवसे एव भीतिं प्राप्य धावनमेव कुर्युः, पुनः आचार्यस्य समीपं नागच्छेयुः, भोः एतत् तु बहु क्लिष्टमस्ति। अतः प्रथमे दिवसे बहु न पाठयति कदापि आचार्यः, किञ्चित् पाठयति इति सम्प्रदायानाम् अवधारणम्। तर्हि अत्र तु हेत्वर्थः अस्ति। अधुनैव भवता उच्यते यत् हेत्वादिषु टप् टप् हेत्वादिषु टप् प्रत्ययः न भवेत्, एतदर्थम् अण् प्रत्ययः कृतः। तर्हि क्षेमकरः इति प्रयोगः तु प्रसिद्धः अस्ति, श्रूयते खलु। कथम् इति चेत् तत्र उच्यते कर्मणः शेषत्वविवक्षायां पचाद्यच्, नाम अत्र क्षेमम् इति यत् कर्म वर्तते तत्र शेषविवक्षा क्रियते, कर्मत्वविवक्षा न क्रियते। ततः क्षेमस्य करः क्षेमकरः इति सिद्धं भवति। हम्म। अतः क्षेमस्य करः तत्र क्षेमस्य करोति इति विग्रहे, अतः मातुः स्मरति इत्यादयः प्रयोगाः श्रुताः स्युः भवद्भिः। क्षेमस्य करोति इति विग्रहे तत्र क्षेम इति षष्ठ्यन्ते उपपदे, नाम सम्बन्ध शेषः नाम सम्बन्धः, शेषः नाम षष्ठी शेषे इति अस्ति खलु, तस्य भावः शेषत्वम्। शेषत्वविवक्षा नाम सम्बन्धविवक्षायां तत्र क्षेमस्य करोति इति विग्रहे क्षेम इति षष्ठ्यन्ते उपपदे कृ धातोः टप् प्रत्यय तत्र अच् प्रत्ययः भवति। टप् प्रत्ययः न अच् प्रत्ययः भवति केन? नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यनेन। अतः क्षेम ङस् पच् अच्, अचः अ अवशिष्यते। सोदात्परातिपदिकत्वेन ङसः लुक्, क्षेम पच् अ क्षेम क्षन्तव्य क्षेम कृ अ पच् अ इति न, कृ अ धातोः गुणः पूर्णरपरः, क्षेमकर अक्षेमकर विभक्तिकार्यकृते क्षेमकरः इति। अथवा शेषत्वविवक्षा अत्र प्रकारान्तरेणापि कर्तुं शक्यते, नाम अत्र उपपदसमासः एव न स्वीकरणीयः, षष्ठीसमासः एव स्वीकरणीयः। तदर्थं करः इति प्रयोगः भिन्नतया साधनीयः। करोति इति करः तावदेव, यथा पचति इति पचः तद्वत् करोति इति करः। क्षेमस्य करः क्षेमकरः, सः कः? सः अल्पारम्भः।
एवं प्रकारान्तरेणापि प्रयोगाः सिद्धाः भवन्ति इति भावः। अवगम्यते वा मान्यः? तर्हि तत्र अर्थे भेदः अस्ति वा महोदय? तत्र क्षेमकारः न, क्षेमकरः अर्थापि स एव लभ्यते, परन्तु स अत्र एव यत् लभ्यते। कर्म भवति तत् कर्म अस्माभिः इदानीं कर्मत्वेन न, शेषत्वेन नाम सम्बन्धत्वेन विवक्ष्यते। यथा अस्तु। तत्र षष्ठीशेषे इत्यत्र उच्यते, कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठी एव। अत एव तत्र मातरं स्मरति इति इत्यत्र कर्मभूता अस्ति या माता, तया साकं स्मर्तुः सम्बन्धविवक्षा यदि क्रियते तर्हि सा माता तत्र सम्बन्धत्वेन नाम शेषकोटौ प्रविशति, नाम तत्र सम्बन्धत्वेन षष्ठी भवति। अस्ति सा कर्मभूता एव, परन्तु तत्र शेषत्वेन यदा विवक्षा क्रियते तर्हि सा षष्ठ्यन्ततया विपरिणमिता भवति। अतः तत्र प्रयोगः अस्ति, तत्र उदाह्रियन्ते मातुः स्मरति इति। अर्थः कः तस्य? मातरं स्मरति इत्येव अर्थः। तद्वत् प्रकृते अपि क्षेमस्य करोति इत्यत्र को अर्थः? नाम क्षेमं करोति इत्येव अर्थः। परन्तु तर्हि इदानीं कर्मभूतम् उपपदं न स्थितं तावदेव। इदानीं तु षष्ठ्यन्तम् उपपदं स्थितं, यतः शेषत्वेन तत्र विवक्षा कृता वर्तते। तथा चेत् टप् प्रत्ययस्य क्षन्तव्यम्, अच् प्रत्ययस्य कृते बाधः नास्ति। अच् प्रत्ययः हेत्वादिषु न भवेत् इति नास्ति, भवितुमर्हति। ते अत्र अ, अर्थाः सन्ति यदि शेषत्वविवक्षायां भवितुमर्हन्ति। महोदय, एकः संशयः। शेषत्वविवक्षा इत्युक्ते तत्र तु अन्येषु कारकेषु न भवति इति कारणात् शेषत्वम् इति स्वीकरणीयं वा? हा, विवक्षातः कारकाणि भवन्ति इति नियमः अस्ति। अस्तु। कारकाणि विवक्षानुरूपं भवन्ति। इदानीं कर्मत्वेनैव यदि विवक्षा अस्ति, वक्तुम् इच्छा अस्ति यदि, तर्हि तत् कर्मत्वेनैव तिष्ठति। वक्तुः अस्ति, विवक्षा तु वक्तरि भवति। सः तत् शेषत्वेन वक्तुम् इच्छति यदि, तर्हि तर्हि तत्र शेष नाम सम्बन्धः, सम्बन्धे च षष्ठी भवति, षष्ठीमुपयुज्य वदति। यथा अहं सिद्धान्तकौमुदीं पाठयामि, अहं सिद्धान्तकौमुद्या साकं यदि सम्बन्धविवक्षां करोमि मम अथवा मम पाठनस्य, तदा अहं सिद्धान्तकौमुद्याः पाठयामि इति प्रयोगः भविष्यति। एवं समन्वयनं भवति। अस्तु अस्तु। एतद् यदि कदाचित् वयं कौमुद्यां कारकप्रकरणं पठिष्यामः, तत्र अत्यन्तं सूक्ष्मतया एते विचाराः भवन्ति। आगच्छेत् अग्रे, तावत् पर्यन्तं प्राप्स्यामः कदाचित्। अन्यः कोऽपि प्रश्नः अद्यतनपाठमादाय इति अस्ति? कृपया उच्यताम्। अस्तु, मङ्गलाचरणं परिकुरु। अवगतं लक्ष्मणन् जी? आम् आम् आचार्य। मङ्गलाचरणं तर्हि ॐ विश्वानि देव सवितर्तुरितानि पदासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैर्मुनिर्महर्षिभिः हरदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य एषः अस्माकं क्रमे सप्तचत्वारिंशः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।